असुरा इति देव असुराः येषु लोकेषु लोकेष्वस्पर्धन्त अस्पर्धन्त सः स एतम् विष्णुः वामनमपश्यत् अपश्यत्तम् स्वायै देवताया अलभत ततो वै सः स इमान् लोकान् अभ्यजयते वैष्णवम् वामनमा लभेत स्पर्धमानो विष्णुरेव इमान् लोकान् अभिजयति विषम इति विषमेः लभेत विषमा इति विषमाः इव इमे लोकाः समृद्ध्या इन्द्राय समृद्ध्या इति समृद्ध्यै इन्द्राय मन्युमते मन्युमत इति मन्योमते मनस्वते ललामम् प्राशृङ्गमा लभेत संग्रामे संयत्ते संग्राम इति संग्रामे संयत्त इन्द्रियेण संयत्त इति संयत्तेः इन्द्रियेण वै मन्युना मनसा संग्रामम् जयति संग्राममिति संग्रामम् जयतीन्द्रम् इन्द्रमेव मन्युमन्तम् मनस्वन्तमिति मन्योमन्तम् मनस्वन्तग्स्वेन भागधेयेनेति भागधेयेन धावति सः स अस्मिन्निन्द्रियम् मन्युम् मनो दधाति जयति तम् ततो संग्राममिन्द्राय संग्राममिति संग्रामम् इन्द्राय मरुत्वते वृष्णिसक्थमिति वृष्णिसक्थम् लभेत ग्रामकामः ग्रामकाम इन्द्रम् ग्रामकाम इति ग्रामकामः इन्द्रमेव मरुत्वन्तग्स्वेन भागधेयेनेति भागधेयेन धावति सः स अस्मै सजातानिति सजातान्
प्रयच्छति यच्छति ग्रामी ग्राम्येव एव भवति भवति यत् यदृषभः ऋषभस्तेन तेनैन्द्रः ऐन्द्रो यत् यत्प्रश्निः प्रश्निस्तेन तेन मारुतः मारुतः समृद्ध्यै समृद्ध्यै पश्चात् समृद्ध्या इति समृद्ध्यै पश्चात् प्रश्निसक्तः प्रश्निसक्तो भवति प्रश्निसक्त इति प्रश्निसक्तः भवति पश्चादन्ववसायिनी पश्चादन्ववसायिनीमेव पश्चादन्ववसायिनीमिति पश्चात् अन्ववसायिनीम् एवास्मै अस्मै विषम् विषम् करोति करोति सौम्यम् सौम्यम् बभ्रुम् बभ्रुमा आलभेत लभेतान्नकामः अन्नकामः सौम्यम् अन्नकामगित्यन्नकामः सौम्यम् वै वा अन्नम् अन्नगुं सोमम् सोममेव एव स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एव एवास्मै अस्मान्नम् अन्नम् प्रयच्छति यच्छत्यन्नादः अन्नाद एव अन्नाद इत्यन्न अदः एव भवति भवति बभ्रुः बभ्रुर्भवति भवत्येतत् एतद्वै वा अन्नस्य अन्नस्य रूपम् रूपको समृद्ध्यै समृद्ध्यै सौम्यम् समृद्ध्या इति समृद्ध्यै सौम्यम् बभ्रुम् बभ्रुमा आलभेत लभेत यम् यमलम् अलगो राज्याय राज्याय सन्तम् सन्तगो राज्यम् राज्यन्न नोपणमेत् उपणमेत् सौम्यम् उपणमेदित्युपणमेत् सौम्यम् वै वै राज्यम् राज्यगो सोमम् सोममेव एव स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एव एवास्मै अस्मै राज्यम् राज्यम् प्रयच्छति यच्छत्युप उपैनम् एनको राज्यम् राज्यम् नमति नमति बभ्रुः बभ्रुर्भवति भवत्येतत् एतद्वै वै सोमस्य सोमस्य रूपम् रूपगो समृद्ध्यै समृद्ध्या इन्द्राय समृद्ध्या इति समृद्ध्यैः इन्द्राय वृत्रतुरेः वृत्रतुरे ललामम् वृत्रतुर इति वृत्रतुरे ललामम् प्राशङ्गम् प्राशङ्गमा आलभेत लभेत गतश्रीः गतश्रीः प्रतिष्ठाकामः गतश्रीरिति गतश्रीः प्रतिष्ठाकामः पाप्मानम् प्रतिष्ठाकाम इति प्रतिष्ठाकामः पाप्मानमेव एव वृत्रम् वृत्रम् तीर्त्वा तीर्त्वा प्रतिष्ठाम् गच्छति प्रतिष्ठामिति प्रतिष्ठा
गच्छतीन्द्राय इन्द्रायाभिमादिघ्ने अभिमादिघ्ने ललामम् अभिमादिघ्न इत्यभिमादिघ्ने ललामम् प्राशृङ्गम् प्राशृङ्गमा आलभेत लभेत यः यः पाप्मनाः पाप्मना गृहीतः गृहीतः स्यात् स्यात् पाप्मा पाप्मा वै वा अभिमादिः अभिमादिरिन्द्रम् अभिमादिरित्यभिमादिः इन्द्रमेव एवाभिमादिहनम् अभिमादिहनग्स्वेन अभिमादिहनमित्यभिमादिहनम् स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एवास्मात् अस्मात् पाप्मानम् पाप्मानमभिमादिम् अभिमादिम् अभिमादिमित्यभिमादिम् प्रणुदते नुदत इन्द्राय इन्द्राय वज्रणेः वज्रणे ललामम् ललामम् प्राशृङ्गम् प्राशृङ्गमा आलभेत लभेत यम् यमलम् अलगो राज्याय राज्याय सन्तम् सन्तगो राज्यम् राज्यन्न नोपनमेत् उपनमेदिन्द्रम् उपनमेदित्युपनमेत् इन्द्रमेव एव वज्रणम् वज्रणग्स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स एवास्मै अस्मै वज्रम् वज्रम् प्रयच्छति यच्छति सः स एनम् वज्रः वज्रो भूत्यैः भूत्या इन्धे इन्ध उपैनम् एनगो राज्यम् राज्यम् नमति नमति ललामः ललामः प्राशृङ्गः प्राशृङ्गो भवति भवत्येतत् एतद्वै वै वज्रस्य वज्रस्य रूपम् रूपगो समृद्ध्यै समृद्ध्या इति समृद्ध्यै असावादित्यः आदित्यो न व्यरोचत अरोचत तस्मै तस्मै देवाः प्रायश्चित्तिम् प्रायश्चित्तिमैच्छन् ऐच्छन् तस्मै तस्मा एतान् दशर्षभामा दशर्षभामिति दशर्षभाम् अलभन्त तया तयैव अस्मिन् रुचमदधुः अदधुर्यः यो ब्रह्मवर्चसकामः ब्रह्मवर्चसकामः स्यात् ब्रह्मवर्चसकाम इति ब्रह्मवर्चसा कामः स्यात् तस्मा एतान् दशर्षभामा दशर्षभामिति दशर्षभाम् आलभेत लभेतामुम् अमुमेव एवादित्यम् आदित्यग्स्वेन स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति सः स अस्मिन् ब्रह्मवर्चसम् दधाति ब्रह्मवर्चसमिति ब्रह्मवर्चसम् दधाति ब्रह्मवर्चसी
ब्रह्मवर्चस्येव ब्रह्मवर्चसीति ब्रह्मा वर्चसी एव भवति भवति वसन्ता वसन्ता प्रातः प्रातस्त्रीन् त्रीन् ललामान् ललामाना आलभेत लभेत ग्रीष्मे ग्रीष्मे मध्यन्दिने मध्यन्दिने त्रीन् त्रीन् क्षितिपृष्ठान् क्षितिपृष्ठान् शरदि क्षितिपृष्ठानिति क्षितिपृष्ठान् शरद्यपराह्ने अपराह्ने त्रीन् अपराह्न इत्यपराह्ने त्रीन् क्षितिवारान् क्षितिवारान् त्रीणि क्षितिवारानिति क्षितिवारान् त्रीणि वै आदित्यस्य आदित्यस्य तेजागुंसि तेजागुंसि वसन्ता वसन्ता प्रातः प्रातर्ग्रीष्मे ग्रीष्मे मध्यन्दिने मध्यन्दिने शरदि शरद्यपराह्ने अपराह्ने यावन्ति अपराह्न इत्यपराह्ने यावन्त्येव एव तेजागुंसि तेजागुंसि तानि तान्येव एवाव अवरुन्धे रुन्धे त्रयस्त्रयः त्रयस्त्रय त्रयस्त्रय इति त्रयः त्रयः आलभ्यन्ते लभ्यन्तेऽभिपूर्वम् अभिपूर्वमेव अभिपूर्वमित्यभिपूर्वम् एवास्मिन् अस्मिन् तेजः तेजो दधाति दधाति संवत्सरम् संवत्सरम् पर्यालभ्यन्ते संवत्सरमिति संवत्सरम् पर्यालभ्यन्ते संवत्सरः पर्यालभ्यन्त इति परि आलभ्यन्ते संवत्सरो वै संवत्सर इति संवत्सरः वै ब्रह्मवर्चसस्य प्रदाता ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य प्रदाता संवत्सरः प्रदातेति प्रदाता संवत्सर एव संवत्सर इति संवत्सरः एवास्मै अस्मै ब्रह्मवर्चसम् ब्रह्मवर्चसमिति ब्रह्मवर्चसम् प्रयच्छति यच्छति ब्रह्मवर्चसी ब्रह्मवर्चस्येव ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति भवति संवत्सरस्य परस्तात् संवत्सरस्येति संवत्सरस्य परस्तात् प्राजापत्यम् कद्रुम् प्राजापत्यमिति प्राजापत्यम् कद्रुमा आलभेत लभेत प्रजापतिः प्रजापतिः सर्वाः प्रजापतिरिति प्रजापतिः सर्वा देवताः देवता देवतासु देवतास्वेव एव प्रतिष्ठति तिष्ठति यदि विभीयात् दुश्चर्मा भविष्यामि दुश्चर्मेति दुश्चर्मा भविष्यामीति इति सोमापौष्णम् गश्यामम् सोमापौष्णमिति सोमापौष्णम् श्यामः आलभेत लभेत सौम्यः सौम्यो वै देवतया पुरुषः पौष्णाः पशवः स्वयैव अस्मै देवतया पशुभिः पशुभिरिति पशुभिः त्वचम् करोति न दुश्चर्मा भवति दुश्चर्मेति दुश्चर्मा भवति देवाश्च च वै यमश्च अस्मिन् लोके स्पर्धन्त
स यमः यमो देवानाम् देवानामिन्द्रियम् इन्द्रियम् वीर्यम् वीर्यमयुवत अयुवत तद्यमस्य यमस्य यमत्वम् यमत्वम् ते यमत्वमिति यमात्वम् ते देवाः देवाः मन्यन्त अमन्यन्त यमः यमो वै वा इदमभूत् अभोद्यते यद्वयम् वयग्रस्मः स्म इति ते प्रजापतिमिति प्रजापतिम् उपाधावन् अधावन् सः स एतौ प्रजापतिरात्मनः प्रजापतिरिति प्रजापतिः आत्मन उक्षवशौनिः उक्षवशावित्युक्षवशौ निरमिमीत अमिमीतते ते देवाः देवा वैष्णावरुणीम् वशाम् वैष्णावरुणीमिति वैष्णावरुणीम् वशामा अलभन्त ऐन्द्रमुक्षाणम् तम् वरुणेनैव एव ग्राहयित्वा विष्णुना यज्ञेन प्राणुदन्त अनुदन्त ऐन्द्रेणैव अस्येन्द्रियमवृञ्जत अवृञ्जतयः यो भ्रातृव्यवान् स्यात् भ्रातृव्यवानिति भ्रातृव्यवान् स्यात् सः स्पर्धमानो वैष्णावरुणीम् वशाम् वैष्णावरुणीमिति वैष्णावरुणीम् वशामा आलभेत ऐन्द्रमुक्षाणम् वरुणेनैव एव भ्रातृव्यम् ग्राहयित्वा विष्णुना यज्ञेन प्रणुदते नुदत ऐन्द्रेणैव अस्येन्द्रियम् वृङ्गे भवत्यात्मना परास्य अस्य भ्रातृव्यो भवतीन्द्रः इन्द्रो वृत्रमहन्तम् तम् वृत्रो हतः षोडशभिर्भोगैः षोडशभिरिति षोडशभिः भोगैरसिनात् तस्य वृत्रस्य शीर्षतो गावः उदायन् आयन्ताः ता वैदेह्यो तासाम् वृषभो जघनेनो अनोद उदैत् ऐत्तम् तमिन्द्रः इन्द्रो जायत अजायत्सः सोऽमन्यत अमन्यतयः यो वै वा आलभेदमुच्येत आलभेदेत्यालभेद मुच्येतास्मात् पाप्मन इति सः आग्नेयम् कृष्णग्रीवमिति कृष्णग्रीवम् अलभत ऐन्द्रमृषभम् तस्याग्निः अग्निरेव स्वेन भागधेयेनोपसृतः भागधेयेनेति भागधेयेन उपसृतः षोडशधा उपसृत इत्युपसृतः षोडशधा
षोडशधेति षोडशधा वृत्रस्य भोगानपि अप्यदहत् अदहदैन्द्रेण ऐन्द्रेणेन्द्रियम् इन्द्रियमात्मन् आत्मन्नधत्त अधत्त यः पाप्मना गृहीतः स्यात् स आग्नेयम् कृष्णग्रीवमिति कृष्णग्रीवम् लभेत ऐन्द्रवृषभम् वृषभमग्निः अग्निरेव अस्य स्वेन भागधेयेनोपसृतः भागधेयेनेति भागधेयेन उपसृतः पाप्मानम् उपसृत इत्युपसृतः पाप्मानमपि दहत्यैन्द्रेण ऐन्द्रेणेन्द्रियम् इन्द्रियमात्मन् आत्मन् धत्ते मुच्यते पाप्मनः पाप्मनो भवत्येव द्यावा पृथिव्याः धेनुम् द्यावा पृथिव्यामिति द्यावा पृथिव्याम् धेनुमा आलभेत योगपरुद्धो नयोः योगपरुद्ध इति ज्योगे अपरुद्धः अनयोरिः हि वै वा एषोऽप्रतिष्ठितः अप्रतिष्ठितो च अप्रतिष्ठित इत्यप्रतिष्ठितः अथैषः एष योगपरुद्धः अपरुद्धो द्यावा पृथिवी अपरुद्ध इत्यपरुद्धः द्यावा पृथिवी एव द्यावा पृथिवी इति द्यावा पृथिवी एव स्वेन भागधेयेनेति भागधेयेन उपधावति ते एवैनम् प्रतिष्ठाम् गमयतः प्रतिष्ठामिति प्रतिष्ठाम् गमयतः प्रत्येव तिष्ठति पर्यारिणी भवति पर्यारीव इव हि एतस्य राष्ट्रयः योगपरुद्धः समृद्ध्यै योगपरुद्ध इति ज्योगे अपरुद्धः समृद्ध्यै वायव्यम् समृद्ध्या इति समृद्ध्यै वायव्यम् वत्समा आलभेत वायुर्वै वा अनयोर्वत्सः वत्स इमे वै वा एतस्मै लोकाः अपशुष्काविट् अपशुष्का इत्यपशुष्काः विडपशुष्का अपशुष्काथ अपशुष्केत्यपशुष्काः अथैषः एष योगपरुद्धः अपरुद्धो वायुम् अपरुद्ध इत्यपरुद्धः वायुमेव स्वेन भागधेयेनेति भागधेयेन उपधावति सः स इमान् लोकान् विषम् प्रदापयति प्रास्मै इमे लोकाः स्रुवन्ति भुञ्जत्येनम् पिडुप उपतिष्ठते तिष्ठत इति तिष्ठते इन्द्रो बलस्य
अपौर्णोत् और्णोत्सः स यः य उत्तमः उत्तमः पशुः उत्तम इत्युत्तमः पशुरासीत् आसीत्तम् तम् पृष्ठम् प्रति सङ्गृह्योत् सङ्गृह्येति सङ्गृह्य उदक्षिदत् अक्षिदत्तम् तगुम् सहस्रम् पशवो नो अलोत् उदायन् आयान् सः स उन्नतः उन्नतो भवत् उन्नत इत्युत नतः अभवद्यः यः पशुकामः स्यात् पशुकाम इति पशुकामः स्यात् सः स एतमैन्द्रम् उन्नतमित्युत नतम् लभेतेन्द्रम् इन्द्रमेव एव स्वेन भागधेयेनेति भागाधेयेन उपधावति सः स एवास्मै पशून् प्रयच्छति यच्छति पशुमानिति पशुमान् एव भवत्युन्नतः उन्नतो भवति उन्नत इत्युत नतः भवति साहस्री वै वा एषा लक्ष्मी यदुन्नतः उन्नतो लक्ष्म्या उन्नत इत्युत नतः लक्ष्म्यैव एव पशोणव अवरुन्धे यदा सहस्रम् पशोन् प्राप्नुयादथ प्राप्नुयादिति प्राप्नुयात् अथ वैष्णवम् वामनमा लभेतैतस्मिन् वै तत्सहस्रमधि अतिष्ठत् तस्मादेषः एष वामनः समीशितः पशुभ्यः समीशित इति समीशितः पशुभ्य इति पशुभ्यः एव प्रजातेभ्यः प्रजातेभ्य इति प्रजातेभ्यः प्रतिष्ठाम् दधाति प्रतिष्ठामिति प्रतिष्ठाम् दधाति कः कोऽर्हति सहस्रम् पशून् प्राप्तुमिति प्राप्तुम् इत्याहुः अहोरात्राण्येव अहोरात्राणीत्यहः रात्राणि एव सहस्रको सम्पाद्येति सम्पाद्य लभेत पशवो वै वा अहोरात्राणि पशून् अहोरात्राणीत्यहः रात्राणि पशूनेव एव प्रजातान् प्रतिष्ठानिति प्रजातान् प्रतिष्ठाम् गमयति प्रतिष्ठामिति प्रतिष्ठाम् गमयति ओषधीभ्यो वेहतम् ओषधीभ्य इत्योषधीभ्यः वेहतः लभेत प्रजाकाम ओषधयः प्रजाकाम इति प्रजाकामः ओषधयो वै वा एतम् प्रजायै प्रजाया इति प्रजायै परिबाधन्ते यः अयम् प्रजायै सन् प्रजाया इति प्रजायै सन् प्रजामिति प्रजाम् न विन्दत ओषधयः खलु वै
वा एतस्यै सोतुमपि अभिघ्नन्ति घ्नन्ति या वेहद्भवति भवत्योषधीः ओषधीरेव स्वेन भागधेयेनेति भागधेयेन उपधावति धावति ताः ता एवास्मै स्वाद्योनेः प्रजामिति प्रजाम् जनयन्ति विन्दते प्रजावापः प्रजामिति प्रजाम् आपो वै वा ओषधयोऽसत् असत्पुरुषः पुरुष आपः आप एवास्मै अस्मासतः सद्ददति तस्मादाहुर्यः यश्च चैवम् एवं वेदयः यश्च च नापः आपस्तु त्वा वासतः असतः ददतीति ऐन्द्रीयो सूतवशामिति सूतवशाम् लभेत भूतिकामो जातः भूतिकाम इति भूतिकामः अजातो वै वा एषः एषयः योऽलम् भूत्यै सन्भूतिम् भूतिर्न प्राप्नोतीन्द्रम् प्राप्नोतीति प्राप्नोति इन्द्रम् खलु वै वा एषा सूत्वा वशा अभवदिन्द्रम् इन्द्रमेव स्वेन भागधेयेनेति भागधेयेन उपधावति धावति सः स एवैनम् भूतिम् गमयति भवत्येव यगं सोत्वा वशा स्यात् तमैन्द्रमेव लभेतैतत् एतद्वामतत् तदिन्द्रियम् इन्द्रियगं साक्षादेव साक्षादिति साक्षात् एवेन्द्रियम् इन्द्रियमव अवरुन्धे रुन्ध ऐन्द्राग्नम् पुनरुत्सृष्टम् ऐन्द्राग्नमित्यैन्द्राग्नम् पुनरुत्सृष्टमिति पुनः उत्सृष्टम् लभेतयः य तृतीयात् पुरुषात् सोमन्न न पिबेत् विच्छिन्नो वै विच्छिन्न इति विच्छिन्नः वा एतस्य सोमपीठो यः सोमपीठ इति सोमपीठः यो ब्राह्मणः सन्ना तृतीयात् काल आगते यजते ब्रह्मवादिनो वदन्ति सत्त्वा अध्वर्युस्यात् यो यतो यज्ञम् प्रयुङ्क्ते तदेनम् प्रतिष्ठापयतीति वादाध्वर्युर्यज्ञम् प्रयुङ्क्ते देवा गातुमिदो गातुम् वित्त्वा गातुमितेत्याह
अत एव यज्ञं प्रयुङ्क्ते तदेनं प्रतिष्ठापयति प्रतिष्ठति प्रजया पशुभिर्यजमानः श्रियः कान्ताय कल्याण निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ॐ